श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। दशकं 48 नलकूबरमणिग्रीवयोः शापमोक्षः। मुदा सुरौघैस्त्वम् उदारसम्मदैः उदीर्य दामोदर इत्यभिष्टुतः मृदूदरस्वैरमुलूखलेलगन् अदूरतो द्वौ कगुभावुदैक्षथाः कुबेरसूनुर्नलकूबराभिधः परो मणिग्रीव इति प्रथां गतः महेशसेवाधिगतश्रियोन्मदौ चिरं किल त्वद्विमुखावखेलताम् सुरापगायां किल तौ मदोत्कटौ सुरापगायत् बहुयौवतावृतौ विवाससौ केलिपरौ स नारदः भवत्पदैकप्रवणो निरैक्षत भिया प्रियालोकमुपात्तवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवत् भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवामवाप्तौ कगुभात्मतां चिरं हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् इतीरितौ तौ भवति क्षणस्पृहां गतौ व्रजान्ते कगुभौ बभूवतुः अतन्द्रमिन्द्रद्रुयुगं तथाविधं समेयुषा मन्थरगामिना त्वया तिरायितोलूखलरोधनिर्धुतौ चिराय जीर्णौ परिपातितौ तरु अभाजिशाखिद्वितयं यदा त्वया तदैव तद्गर्भतलान्निरेयुषां महात्विषा यक्षयुगेन तत्क्षणात् अभाजि गोविन्द भवानपि स्तवैः इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादात् भवदङ्घ्रिमागतौ गतौ व्रणानौ खलु भक्तिमुत्तमां ततस्तरुद्धारणदारुणारवप्रकम्पि सम्पातिनि गोपमण्डले विलज्जित त्वज्जननी मुखे क्षिणा व्यमोक्षिनन्देन भवान् विमोक्षतः महीरुहोर्मध्यगतो भतार्भको हरे प्रभावादपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गतात्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।